ॐ अविश्रान्तं पत्युर्गुणगणकधाम्रेण जपा जपा पुष्पच्छाया तव जननी जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृषदच्च च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। ॐ अविश्रान्तं पत्युर्गुणगणकधाम्रेण जपा जपा पुष्पच्छाया तव जननी जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृषदच्च च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। ॐ अविश्रान्तं पत्युर्गुणगणकधाम्रेण जपा जपा पुष्पच्छाया तव जननी जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृषदच्च च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। ॐ अविश्रान्तं पत्युर्गुणगणकधाम्रेण जपा जपा पुष्पच्छाया तव जननी जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृषदच्च च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। ॐ अविश्रान्तं पत्युर्गुणगणकधाम्रेण जपा जपा पुष्पच्छाया तव जननी जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृषदच्च च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। ॐ अविश्रान्तं पत्युर्गुणगणकधाम्रेण जपा जपा पुष्पच्छाया तव जननी जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृषदच्च च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। ॐ अविश्रान्तं पत्युर्गुणगणकधाम्रेण जपा जपा पुष्पच्छाया तव जननी जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृषदच्च च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। ॐ अविश्रान्तं पत्युर्गुणगणकधाम्रेण जपा जपा पुष्पच्छाया तव जननी जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृषदच्च च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा।